श्रीमद्भागवत महापुराणम् प्रथमोऽध्यायः। जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोञ्जितकैतवोऽत्र परमो निर्मत्सराणां शतां वेद्यं वास्तवमतृवस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं सुखमुखादमृताद्रवशं युतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे ऋषयः सौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत त एकदा तु मुनयः प्रातर्हूतहुताग्नयः सत्कृतं सूतमासीनम् अप्रच्छूरिदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्यधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूत परावरविदो विदुः वेत्थत्वं सौम्य तत्सर्वं तत्त्वातस्तदनुग्रहात् ब्रूयुः सिद्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद्विनिश्चितं पुंसामेकान्ततः श्रेयस्तन्नः संसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनः मन्दः सुमन्दमतयो मन्दभाग्या ह्युपद्रुतः भूरीडि भूरि कर्माणि श्रोतव्यानि विभागसः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहीणः श्रद्दधानानां येनात्मा सम्प्रसीदति सूतजानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वासुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूषमाणानामर्हस्यङ्गानुवर्णितुं यस्य अवतारो भूतानां क्षेमाय च भवाय च आपन्नः संसृतिं घोरां यन्नाम विवशो गृह्णन् तत्र सद्यो विमुच्येत यद्बिभेति स्वयं भयम् सद्यः पुनन्त्युपस्पृष्टा स्वर्धुन्यापोऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकेऽड्यकर्मणः शुद्धिकामो न शृणुयाद्यश कलिमलापहम् तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहीणः श्रद्दधानानां लीलया दधतः कलः अथाख्याहि हरेर्धीमन्नवतारकथः सुवाः लीला विदधतः स्वैरामीश्वरस्यात्ममायया वयं तु न वितृप्याम उत्तमश्लोकविक्रमे यच्छृण्वतां रसज्ञानं स्वादु स्वादु पदे पदे कृतवान् किल वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमाज्ञाय क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः त्वं नः संदर्शितो धात्रा दुस्तरं निस्थितिर्सतां कलिं सत्त्वहरं पुंसां कर्णधार इवार्णवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामधुनोपेते धर्मः कं शरणं गत। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने प्रथमोत्सवः। श्रीकृष्णार्पणमस्तु।